नमो तस्सा भगवतो अरहतो सम्मा सम्बुद्धस्सा। नमो तस्सा भगवतो अरहतो सम्मा सम्बुद्धस्सा। नमो तस्सा भगवतो अरहतो सम्मा सम्बुद्धस्सा। बुद्धं शरणं गच्छामि, धम्मं शरणं गच्छामि, संघं शरणं गच्छामि। द्वितीयंपि बुद्धं शरणं गच्छामि, द्वितीयंपि धम्मं शरणं गच्छामि, द्वितीयंपि संघं शरणं गच्छामि, तृतीयंपि बुद्धं शरणं गच्छामि, तृतीयंपि धम्मं शरणं गच्छामि, तृतीयंपि संघं शरणं गच्छामि। इतिपिसो भगवानहं सम्मा सम्बुद्धो विद्याचरणसम्पन्नो सुगतो लोकविदु अनुत्तरो पुरीसदम्मसारथी सत्था देवमनुस्सानं बुद्धो भगवाति स्वाक्षातो भगवता धम्मो संदिग्धिको अकालिको एहि पस्सिकोपनयिको पश्चात्तं वेदितव्यो विन्युहीति। सुपटिपन्नो भगवतो सावकसंगो उजुपटिपन्नो भगवतो सावकसंगो न्यायपटिपन्नो भगवतो सावकसंगो सामीचिपटिपन्नो भगवतो सावकसंगो। यदिदं चत्तारि पुरिसयुगानि अट्ठपुरिसपुग्गला एष भगवतो सावकसंगो। आहुनैयो पाहुनैयो दक्षिणैयो अंजलिकरणियो अनुत्तरं क्रियन्तेतं लोकस्साति। वन्दामि चेतियं सब्बठानेषु पतिथितं शारीरिकधातु महाबोधि बुद्धरूपं सकलं सदा कायेन वाचा चित्तेन पमादेन मया कतं अच्चयो खममे भन्ते भूरि पञ्यो तथागतो। यस्य मूले निसिन्नो वसवारि विजयम् अकाम पत्तो सप्पनितं सत्था वन्दे तं बोधिपादपम्। इमे हेते महाबोधि लोकनाजे निश्चिताम् अहं पीते नमस्सामि बोधिराजा नमस्तुते। पठमं बोधिपल्लङ्कं द्वितीयं अनिमिषं तृतीयं चक्रमनं षष्ठं चतुर्थं रत्नाकरं पंचमं गजपालं च मुचलिन्दं च षष्ठमं सप्तमं राजायतनं वन्दे तं बोधिपादपम्। इमाय धम्मानुधम्मपटिपत्तिया बुद्धं पूजेमि, इमाय धम्मानुधम्मपटिपत्तिया धम्मं पूजेमि, इमाय धम्मानुधम्मपटिपत्तिया संघं पूजेमि।
अद्दा इमाय धम्मानुधम्म पटिपत्तिया जाति जरा व्याधि मरणं मा परिमुच्यसामि समन्ता चक्रवालेषु अत्रागच्छन्तु देवता सद्धम्मं मुनिराजस्स सुनन्तु सखमोक्षदन् धम्मसवनकालोऽयं वदन्ता धम्मसवनकालोऽयं वदन्ता परीतधम्मसवनकालोऽयं वदन्ताति नमो तस्सा भगवतो अरहतो सम्मा सम्बुद्धस्सा नमो तस्सा भगवतो अरहतो सम्मा सम्बुद्धस्सा नमो तस्सा भगवतो अरहतो सम्मा सम्बुद्धस्सा एवमेषु तङ्गेकं समयं भगवा सावधीय विहरति जेतवने अनाथपिण्डिकस्य आरामे अतको अनन्तरा देवता अभिकन्ताय रत्तिया अभिकन्तवन्ना केवलकम्पं जेतवनं उभासेत्वा येन भगवाते उपसङ्गमित्वा भगवन्तम् अभिवादयित्वा एकमन्तम् अट्ठासि एकमन्तम् स्थिता कोसा देवता भगवन्तम् गाताय अज्जभासि बहुदेवा मनुष्या च मङ्गलानि अचिन्तयन् आकगमानासुत्थानं ब्रूहि मङ्गलमुत्तमम् असेवना च बालान् पण्डितानं च सेवना पूजा च पूजनीयानं एतं मङ्गलमुत्तमम् पतिरूपदेशवासो च उपेत्सकतपुण्यता अन्तसम्पापनिधि च एतं मङ्गलमुत्तमम् बाहु सज्जन्सि पञ्च विनयो च सुशिक्षितो सुभाषिता च या वाचा एतं मङ्गलमुत्तमम् माता पितुपठानं उत्तदारस्य सङ्गहो वा अनाकुलात्कम्मन्ता एतं मङ्गलमुत्तमम् दानं च धम्मचर्या च नाटकानं च सङ्गहो अनवज्जानि कम्मानि एतं मङ्गलमुत्तमम् आरती वीरति पापा मज्जपाना च संयमो अपमादो च धम्मेषु एतं मङ्गलमुत्तमम् कारवो च निवातो च सन्तुष्ठी च कृतन्युता कालेन धम्मसवनम् एतं मङ्गलमुत्तमम् खन्ति च सत्सता समनानं च दर्शनं कालेन धम्मसाकञ्चा एतं मङ्गलमुत्तमम् तपो च ब्रह्मचर्यं च अरियसच्चानदर्शनं निब्बानसच्चिकिरिया च एतं मङ्गलमुत्तमम् कुट्टस्य लोकधम्मेहि चित्तं यस्सनकम्पति अशोकविरतं खेमम् एतं मङ्गलमुत्तमम् एतादृशानि कत्वानं सप्तपमराजिताम् सप्तस्थुति गच्छन्ति तं तेषां मङ्गलमुत्तमन्ति यानि भूतानि समागतानि भूमानि वा यानिव अन्तलिखे सप्तेव भूता सुमना भवन्तु अथोऽपि सकञ्च शृण्वन्तु भासतं
तस्माहि भूतानि सामेत सर्वे मेत्तं करोथ भानुसीयापजाय दिवाचरत्तूच हरन्ति ये बली तस्माहीने रक्षत अपमत्तां यं किञ्जीवितं इदं वाहुरं वा सग्गेषु वायं रत्नं पनीतं नरो समं अत्थि तथागतेन इन्दपि बुद्धेरतनं पनीतं एतेन सज्जेन सुबद्धि होन्तु कैयं विरागं अमन्तं पनीतं यथ जग्गासक्कमुनि समाहितो न तेन धम्मेन समत्ति किञ्चिदपि धम्मे रतनं पनीतं एतेन सज्जेन सुबद्धि होतु यं बुद्धसेट्टो परिवन्नयि सूचि समाधिमनन्तरिकन्नमाहो समाधिना तेन समो न विज्जति इन्दपि धम्मे रतनं पनीतं एतेन सज्जेन सुबद्धि होन्तु ये पुङ्गला अट्ठशतं पसत्था चत्तारि एतानि युगानि होन्ति ते दक्षिणेया सुगतस्य सावका एतेषु दिनानि महफलानि इन्दपि संगे रतनं पनीतं एतेन सज्जेन सुबद्धि होतु येषु उपयुक्ता मनसा दल्लेन निक्कामिनो गौतमशासनमपि ते पत्तिपत्तामन्तं विहङ्गं लब्धा मुदा निपुन्ति गुन्नमाना इन्दपि संगे रतनं पनीतं एतेन सज्जेन सुबद्धि होतु यथिन्दखिलोपथ विसितोषिया चक्षुभिवातेहि असक्पकम्पियो तथूपमं सपूरियं वदामि यो वर्यसच्चानि अवेत्सपස්සति इन्दपि संगे रतनं पनीतं एतेन सज्जेन सुबद्धि होतु ये अर्यसच्चानि युवा वयन्ति गम्भीरपन्नेन सुदेशितानि किञ्चापि ते होन्ति भूसङ्पमत्ता न ते भवङ्गट्ठमया दीयन्ति इन्दपि संगे रतनं पनीतं एतेन सज्जेन सुबद्धि होन्तु सहावस्सदस्सन सम्पदाय तयस्तु धम्मा जहिता भवन्ति सत्कायदिद्धि वीचिकिञ्चिन्तं शिलं बन्तं वापि यथन्ति किञ्चित् चतुःपायैः स विप्पमुत्तो सच्चाभिधानानि अभवोकान्तु इन्दपि संगे रतनं पनीतं एतेन सज्जेन सुबद्धि होतु हिंसापि शोकं करोति पापकं कायेन वाचा उदचेतसा वा अभव्यसो तस्य पटिच्छदाय अभवतादित्यपदस्य उत्ता इन्दपि संगे रतनं पनीतं एतेन सज्जेन सुबद्धि होतु वनपगुम्बे यत पुष्सितज्ञे गिम्हानमासे पठमस्मि किं तथूपमं धनं धम्मवरङ्गदेशै निब्बानगामि परमं हिताय इन्दपि बुद्धे रतनं पनीतं एतेन सज्जेन सुबद्धि होतु वरो वरन्नो वरदो वराहरो अनुत्तरो धम्मवरं अदेशै इन्दपि बुद्धे रतनं पनीतं एतेन सज्जेन सुबद्धि होतु हीनपुराणं नवनत्थि सम्भवं विरक्तचित्ता यतिके भवस्मि ते हीनबीजा अवीरुल्लिछन्दा निबन्ति धीरा यथायं पदीपो इन्दपि संगे रतनं पनीतं एतेन सज्जेन सुबद्धि होतु यानि दभुतानि समागतानि पुम्मानि वा यानि व अन्तलिखे तथागतं देवमनुष्यपूजितं बुद्धं नमस्सामं सुबद्धि होतु यानि दभुतानि समागतानि पुम्मानि वा यानि व
तलिखे तथागतं देवमनुस्सपूजितं धम्मे नमस्सामं सुबत्ति होतु यानि दभूतानि समागतानि गुम्मानि वा यानि व अन्तलिखे तथागतं देवमनुस्सपूजितं संगं नमस्सामं सुबत्ति होतुति करणीयमत्तकुशलेन यन्तं सन्तं पदमभिसम्यच्च सुकोजुच सहुजुच सुवत्सो तस्समुदो अनतिमानि सन्तुसकोच सुभरोच अपकिच्चोच सल्लहूकवुत्ति सतीन्द्रियोच निपकोच अपगभो कुलेषु अननुगिद्धो उन्नत खुद्धं समाचरे किञ्चिनं विन्यु परे उपयवेदेयु सुखिनो वा खेमिनो होन्तु सब्बे सत्ता भवन्तु सुखितत्ता एके जीपानभुद्धन्ति तसा वा थावरा वा नवशेषा दीघा वा ये महन्ता वा मध्यमा रसकानु कथूला दिट्ठा वा एव दिट्ठा ये चतुरे वसन्ति अविदुरे भूता वा सम्भवेसि वा सब्बे सत्ता भवन्तु सुखितत्ता न परो परं निकुम्बेत नाति मन्नेत कथञ्चि न कञ्चि व्यारोसना पटीकसन्नामन्यस्य दुःखमिच्छय्यम् माता यथं नीयं पुत्रं आयुषा एकपुत्रं नुरक्के एवं सर्वभूतेषु मानसं भावये अपरिमाणं मेन्तं च सब्बलोकस्मि मानसं भावये अपरिमाणम् उद्दयं अधूत्स तिरीयं च असमन्धाम् अवेरं सम्पत्तं तिष्ठं सरन्निसिन्नो वा शयानि वा यावतस्स विगसितो एतं सन्धि अडित्थेयं ब्रह्ममेतं विहारमिदमाहु दिट्ठिंस अनुपङ्गमं शीलवादस्सनेन सम्पन्नो कामेषु विनयङ्गेधं न हि जातु गम्भसेयं पुनरेत्येति बाहुसहस्राभिनिमितसाउदन्तं गिरिमेखलं उदितघोरससेनमारं दानादिधम्मविधिना जित्वा मुनिन्दो तं तेजसा भवतु ते जयमङ्गलानि मारातिरेकविद्युत्सब्बरत्ति घोरं वनालवकमकमर्थयखं खन्ति सुदन्तविधिना जित्वा मुनिन्दो तं तेजसा भवतु ते जयमङ्गलानि नालागिरिगजवरं गतिमत्तभूतं तावक्किचक्रमसनीव सुदारुणं मेतं कुशेखविधिना जित्वा मुनिन्दो तं तेजसा भवतु ते जयमङ्गलानि उत्खितखड्गमतिहतसुदारुणं धावन्ति योजनपन्थाङ्गुलिमालवन्तं इन्दीविसङ्गतमनो जित्वा मुनिन्दो तं तेजसा भवतु ते जयमङ्गलानि कत्वानकट्ठमुदरं इव गपिनीया चिन्तायतुत्थवचनं जनकाय मज्जै सन्तेन सोमविधिना जित्वा मुनिन्दो तं तेजसा भवतु ते जयमङ्गलानि सच्चं विहाय मतिसच्चकवादकेतुं वादाभिरोपितमनम् अति अन्धभूतं पय्यापदीपजलितो जित्वा मुनिन्दो तं तेजसा भवतु ते जयमङ्गलानि नन्दोपनन्दभुजगं विबुधं महेन्द्रीपुत्तेन थेरभुजगेन दमापयन्तो इन्दूपदेशविधिना जित्वा मुनिन्दो तं तेजसा भवतु ते जयमङ्गलानि दुग्गाहदिभुजगेन सुदट्टहत्तं ब्रह्मा विशुद्धिजुतिमिन्दिबकाविधानं
आनागदेन विधिना जित्वा मुनिन्दो तं तेजसा भवतु ते जयमङ्गलानि एतापि बुद्धजयमङ्गल अट्ठगाथा यो वाचको दिनदिने सरते मतन्ति हित्वाननेकविविधानि चुपद्दवानि मोक्षं सुखं गतिमय्य नरो सपय्यो अविद्या पच्चया संखारा संखार पच्चया विज्ञानं विज्ञान पच्चया नाम रूपं नाम रूप पच्चया सळायतनं सळायतन पस्सो पस्स पच्चया वेदना वेदना पच्चया तन्ना तन्ना पच्चया उपादान उपादान पच्चया भवो भव पच्चया जाति जाति पच्चया जरा मरण शोक परिदेव दुःख दोमनस्सूपायासा भवन्तन्ति एवमे तस्य केवलस्य दुःखखण्डस्य समुदयो होति अविद्यायतेव अशेष विराग निरोधो संखार निरोधा विज्ञान निरोधा नाम निरोधा सळायतन निरोधा फस्स निरोधा वेदना निरोधो तन्ना निरोधा उपादान निरोधा भव निरोधा जाति निरोधा जरा मरण शोक परिदेव दुःख दोमनस्सूपायासा निरुध्यन्ति एवमेतस्य केवलस्य दुःखखण्डस्य निरोधो होतीति अनेक जाति संसारं संदाविंसं गहंकारं गवेशन्तु दुःख जाति पुनः गहकारक तिथोसी पुन्नंगेहं काहसी सब्बाते फासुका बग्गा गहं कुठं विसंखन्तं विंसखारं गतं चित्तं तन्नानं खगमज्जगा सप्प पापस्य अकरणं कुशलस्य उपसम्पदा सचित्त परियोदपनं एतं बुद्धानशासनं कंति परम तपोतितिखा निब्बान परम वदन्ति बुद्धा नहि पप्पजितो परूपघाती समनो होति परं विहेठयन्तो अनूपवादो अनूपघातो पति मोक्षे च संवरो मत्तन्नुतात् भन्तस्मि पन्तञ्च शयनासनं अधिचित्ते च या योगे तं बुद्धानशासनं महाकारुणिको नाथो हिताय सब्बपाणिनं पुरेत्वा पारमी सब्बापत्तो सम्बोधिमुत्तमम् एतेन सच्चवज्जेन होतु ते जयमङ्गलम् जयन्तो बोधियामूले सत्यानन्दिवड्डनो एवं प्रियं जयो होतु जयस्सु जयमङ्गलं सक्त्वा बुद्धरत्नं औषधं उत्तमं वरं हीतं देवमनुस्सानं बुद्धतेजेन सोत्थिना न सत्तु पद्मवासस्ते दुःखा उपेशमेन्तु ते सक्त्वा धम्मरत्नं औषधं उत्तमं वरं परीळ्लाहूपशमनं धम्मतेजेन सोत्थिना न सत्तु पद्मवासस्ते भया उपेशमेन्तु ते सक्त्वा संगरत्नं औषधं उत्तमं वरं आहुनय्यं पाहुनय्यं संगतेजेन सोत्थिना न सत्तु पद्मवासस्ते रोगा उपेशमेन्तु ते यंकिंचिरत्नं लोके विद्यति विविधापतु रत्नं बुद्धसमन्नत्ति तस्मासोत्थि भवन्तु ते यंकिंचिरत्नं लोके विद्यति विविधापतु रत्नं धम्मसमन्नत्ति तस्मासोत्थि भवन्तु ते
यं किञ्चिरतनं लोके विद्यति विविधापतु रतनं संगसमन्नत्थि तस्मासोत्थि भवन्तु ते नत्थि मे शरणं अय्यं बुद्धो मे शरणं वरं एतेन सच्चवज्जेन होतु ते जयमङ्गलं नत्थि मे शरणं अय्यं धम्मो मे शरणं वरं एतेन सच्चवज्जेन होतु ते जयमङ्गलं नत्थि मे शरणं अय्यं संगो मे शरणं वरं एतेन सच्चवज्जेन होतु ते जयमङ्गलं सप्पित्तिवो विभज्यन्तु सप्परोगो विनश्यतु माते भवन्तन्तराया सुखी दीर्घायुको भवतु सप्पमङ्गलं रक्षन्तु सप्पदेवता सप्पबुद्धानुभावेन सदा सोऽस्ति भवन्तु ते भवतु सप्पमङ्गलं रक्षन्तु सप्पदेवता सप्पधम्मानुभावेन सदा सोऽस्ति भवन्तु ते भवतु सप्पमङ्गलं रक्षन्तु सप्पदेवता सप्पसङ्घानुभावेन सदा सोऽस्ति भवन्तु ते नखट्टयक्षभूतानं पापग्रह निवारुण परितस्मानुभावेन होन्तु ते समुपद्रवे आकाशष्ठा च भूमष्ठा देवा नागा महेन्द्रिका पुण्यन्तं अनुमोदित्वा चिररक्षन्तु बुद्धशासनम् आकाशष्ठा च भूमष्ठा देवा नागा महेन्द्रिका पुण्यन्तं अनुमोदित्वा चिरं रक्षन्तु धम्मदेशनम् आकाशष्ठा च भूमष्ठा देवा नागा महेन्द्रिका पुण्यन्तं अनुमोदित्वा चिरं रक्षन्तु मम परं यं दुन्निमित्त अवमङ्गलं च यो चामनापोष पुनः सद्दो पापगहौ दस्सुपीनं अकन्त बुद्धानुभावेन विनाशमेन्तु यं दुन्निमित्त अवमङ्गलं च यो चामनापोष पुनः सद्दो पापगहौ दस्सुपीनं अकन्तं धम्मानुभावेन विनाशमेन्तु यं दुन्निमित्त अवमङ्गलं च यो चामनापोष पुनः सद्दो पापगहौ दस्सुपीनं अकन्तं संघानुभावेन विनाशमेन्तु कायेन वाचा चित्तेन प्रमादेन मया कृतं गच्छयो खममे बन्ते भूरि पय्यं तथागतं कायेन वाचा चित्तेन प्रमादेन मया कृतं गच्छयो खममे धम्मं सन्देहिकाकालिकं कायेन वाचा चित्तेन प्रमादेन मया कृतं गच्छयो खममे संगं पुण्यं खेतं अनोत्तरम् साधु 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 बुद्धं नमामि धम्मं नमामि संघं नमामि